घ्रिकवरद्वन्दम् द्वन्द्वतापनिवारकम् तारकम् भवसिन्धोऽस्य श्रीगुरुम् प्रणमाम्यहम् यस्य देवे परो भक्त्यै यथा देवे तथा गुरौ तस्यैते गहिता ह्यर्थाः प्रकाशन्ते महात्मनः स्थावरम् जङ्गमम् व्याप्तं यत्किञ्चित् सचराचरम् तत्पदं दर्शितुं येन तस्मै श्रीगुरवे नमः चैतन्यशाश्वतशान्तो व्योमान्दायते नमः नमः शिवानन्द नमो यतीन्द्र सन्मार्गदर्शी मम देशिकेन्द्र नमाम्यहं प्रच्चरणविन्दौ कृपाकटाक्षं कुरुदेव नित्यं शरीरं त्वदीयं मनोऽपि त्वदीयम् आत्मा त्वदीयं त्वदीयं सर्वं त्वदीयं मदीयं न किञ्चित् शिवानन्द मे देहि हस्तावलम्बं शिवानन्दनामामृतानन्दवृत्तिः शिवानन्दपादारविन्दानुरक्तिः शिवानन्दसेवापरत्नं हि देहि शिवानन्दमे जन्म जन्मान्तरेऽपि रमणीयबपुं देवं रमणीयसमाश्रितं रमणीयं रमणं प्रणमाम्यहम् वसुदे देवं तं सचाडूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुम्